ॐ श्री विष्णवे नमः। श्री विष्णु सतनामस्तोत्रम्। नारद उवाच। ॐ वासुदेवं हरिकेशं वामनं जलशायिनं जनार्दनं हरिं कृष्णं श्रीवीक्षं गरुडध्वजं वाराहं पुण्डरीकाक्षं नरसिंहं नरकान्तकं अव्यक्तं शाश्वतं विष्णु अनन्तं जयव्यव्ययं नारायणं गदाधक्ष गोविन्दं कीर्तिभाजनं गोवर्धनोधरं देवं भूधरं भुवनेश्वरं वेत्तारं यज्ञपुरुषं यज्ञेशं यज्ञवाहकं चक्रपाणिं गदापाणिं शङ्खपाणिं नरोत्तमं वैकुण्ठं दुष्टदमनं भूगर्वं पीतवाससं त्रिविक्रमं त्रिकालज्ञं त्रिमूर्तिं नन्दिकेशरं रामं हयग्रीवं भीमं रौद्रं भवोद्भवं श्रीपीतं श्रीधरं श्रीशं मङ्गलं मङ्गलायुधं दामोदरं दयोपेतं केशवं केशिसूदनं वरेण्यं वरदं विष्णु मानन्दं वसुदेवजं हरिण्यरेतसं दीप्तं पुराणं पुरुषोत्तमं सकलं निष्कलं शुद्धं निर्गुणं गुणशाश्वतं हिरण्यतनुसङ्काशं सूर्याश्रुतसमप्रभं मेघश्यामं चतुर्बाहुं कुशलं कमलेक्षणं ज्योतिरूपमरूपं च स्वरूपं रूपस्थितं सर्वज्ञं सर्वरूपस्थं सर्वेशं सर्वतोमुखं ज्ञानं कूटस्थं चलं ज्ञानदं परमं प्रभुं योगीशं योगनिष्णान्तं योगिनी योगरूपिणं ईश्वरं सर्वभूतानां वन्दे भूतमयं प्रभुम् इति नामशतं दिव्यं वैष्णवं खलु पापहं व्यासेन कथितं पूर्वं सर्वपापप्रणाशनं यः पठेत् प्रातरुत्थाय स भवेद्वैष्णवो नरः सर्वपापविशुद्धात्मा विष्णुसायुज्यवाप्नुयात् चन्द्रायणसहस्राणि कन्यादानशतानि च कवामलसहस्राणि मुक्तिभागी भवेन्नरः अश्वमेधायुतं पुण्यं फलं प्राप्नोति मानवः। नारद उवाच। ॐ वासुदेवं हरिकेशं वामनं जलशायिनं जनार्दनं हरिं कृष्णं श्रीवीक्षं गरुडध्वजं वाराहं पुण्डरीकाक्षं नरसिंहं नरकान्तकं अव्यक्तं शाश्वतं विष्णु अनन्तं जयव्यव्ययं नारायणं गदाधक्ष गोविन्दं कीर्तिभाजनं गोवर्धनोधरं देवं भूधरं भुवनेश्वरं वेत्तारं यज्ञपुरुषं यज्ञेशं यज्ञवाहकं चक्रपाणिं गदापाणिं शङ्खपाणिं नरोत्तमं वैकुण्ठं दुष्टदमनं भूगर्वं पीतवाससं त्रिविक्रमं त्रिकालज्ञं त्रिमूर्तिं नन्दिकेशरं रामं हयग्रीवं भीमं रौद्रं भवोद्भवं श्रीपीतं श्रीधरं श्रीशं मङ्गलं मङ्गलायुधं दामोदरं दयोपेतं केशवं केशिसूदनं वरेण्यं वरदं विष्णु मानन्दं वसुदेवजं हरिण्यरेतसं दीप्तं पुराणं पुरुषोत्तमं सकलं निष्कलं शुद्धं निर्गुणं गुणशाश्वतं हिरण्यतनुसङ्काशं सूर्याश्रुतसमप्रभं मेघश्यामं चतुर्बाहुं कुशलं कमलेक्षणं ज्योतिरूपमरूपं च स्वरूपं रूपस्थितं सर्वज्ञं सर्वरूपस्थं सर्वेशं सर्वतोमुखं ज्ञानं कूटस्थं चलं ज्ञानदं परमं प्रभुं योगीशं योगनिष्णान्तं योगिनी योगरूपिणं ईश्वरं सर्वभूतानां वन्दे भूतमयं प्रभुम् इति नामशतं दिव्यं वैष्णवं खलु पापहं व्यासेन कथितं पूर्वं सर्वपापप्रणाशनं यः पठेत् प्रातरुत्थाय स भवेद्वैष्णवो नरः सर्वपापविशुद्धात्मा विष्णुसायुज्यवाप्नुयात् चन्द्रायणसहस्राणि कन्यादानशतानि च कवामलसहस्राणि मुक्तिभागी भवेन्नरः अश्वमेधायुतं पुण्यं फलं प्राप्नोति मानवः। नारद उवाच। ॐ वासुदेवं हरिकेशं वामनं जलशायिनं जनार्दनं हरिं कृष्णं श्रीवीक्षं गरुडध्वजं वाराहं पुण्डरीकाक्षं नरसिंहं नरकान्तकं अव्यक्तं शाश्वतं विष्णु
अनन्तं जयव्यव्ययम् नारायणं गदाध्यक्ष गोविन्दं कीर्तिभाजनं गोवर्धनोधरं देवं भूधरं भुवनेश्वरं वेत्तारं यज्ञपुरुषं यज्ञेशं यज्ञवाहकं चक्रपाणिं गदापाणिं शङ्खपाणिं नरोत्तमं वैकुण्ठं दुष्टदमनं भूगर्वं पीतवाससं त्रिविक्रमं त्रिकालज्ञं त्रिमूर्तिं नन्दिकेशरं रामं रामं हयग्रीवं भीमं रौद्रं भवोद्भवं श्रीपीतं श्रीधरं श्रीशं मङ्गलं मङ्गलायुधं दामोदरं दयोपेतं केशवं केशिसूदनं वरेण्यं वरदं विष्णु मानन्दं वसुदेवजं हरिण्यरेतसं दीप्तं पुराणं पुरुषोत्तमं सकलं निष्कलं शुद्धं निर्गुणं गुणशाश्वतं हिरण्यतनुसङ्काशं सूर्याश्रुतसमप्रभं मेघश्यामं चतुर्बाहुं कुशलं कमलेक्षणं ज्योतिरूपमरूपं च स्वरूपं रूपस्थितं सर्वज्ञं सर्वरूपस्थं सर्वेशं सर्वतोमुखं ज्ञानं कूटस्थं चलं ज्ञानदं परमं प्रभुं योगीशं योगनिष्णान्तं योगिनी योगरूपिणं ईश्वरं सर्वभूतानां वन्दे भूतमयं प्रभुं इति नामशतं दिव्यं वैष्णवं खलु पापहं व्यासेन कथितं पूर्वं सर्वपापप्रणाशनं यः पठेत् प्रातरुत्थाय स भवेद्वैष्णवो नरः सर्वपापविशुद्धात्मा विष्णुसायुज्यवाप्नुयात् चन्द्रायणसहस्राणि कन्यादानशतानि च कवामलसहस्राणि मुक्तिभागी भवेन्नरः अश्वमेधायुतं पुण्यं फलं प्राप्नोति मानवः। नारद उवाच ॐ वासुदेवं हरिकेशं वामनं जलशायिनं जनार्दनं हरिं कृष्णं श्रीवीक्ष्यं गरुडध्वजं वाराहं पुण्डरीकाक्षं नरसिंहं नरकान्तकं व्यक्तं शाश्वतं विष्णु अनन्तं जयव्यव्ययं नारायणं गदाध्यक्ष गोविन्दं कीर्तिभाजनं गोवर्धनोधरं देवं भूधरं भुवनेश्वरं वेत्तारं यज्ञपुरुषं यज्ञेशं यज्ञवाहकं चक्रपाणिं गदापाणिं शङ्खपाणिं नरोत्तमं वैकुण्ठं दुष्टदमनं भूगर्वं पीतवाससं त्रिविक्रमं त्रिकालज्ञं त्रिमूर्तिं नन्दिकेशरं रामं रामं हयग्रीवं भीमं रौद्रं भवोद्भवं श्रीपीतं श्रीधरं श्रीशं मङ्गलं मङ्गलायुधं दामोदरं दयोपेतं केशवं केशिसूदनं वरेण्यं वरदं विष्णु मानन्दं वसुदेवजं हरिण्यरेतसं दीप्तं पुराणं पुरुषोत्तमं सकलं निष्कलं शुद्धं निर्गुणं गुणशाश्वतं हिरण्यतनुसङ्काशं सूर्याश्रुतसमप्रभं मेघश्यामं चतुर्बाहुं कुशलं कमलेक्षणं ज्योतिरूपमरूपं च स्वरूपं रूपस्थितं सर्वज्ञं सर्वरूपस्थं सर्वेशं सर्वतोमुखं ज्ञानं कूटस्थं चलं ज्ञानदं परमं प्रभुं योगीशं योगनिष्णान्तं योगिनी योगरूपिणं ईश्वरं सर्वभूतानां वन्दे भूतमयं प्रभुं इति नामशतं दिव्यं वैष्णवं खलु पापहं व्यासेन कथितं पूर्वं सर्वपापप्रणाशनं यः पठेत् प्रातरुत्थाय स भवेद्वैष्णवो नरः सर्वपापविशुद्धात्मा विष्णुसायुज्यवाप्नुयात् चन्द्रायणसहस्राणि कन्यादानशतानि च कवामलसहस्राणि मुक्तिभागी भवेन्नरः अश्वमेधायुतं पुण्यं फलं प्राप्नोति मानवः। नारद उवाच ॐ वासुदेवं हरिकेशं वामनं जलशायिनं जनार्दनं हरिं कृष्णं श्रीवीक्ष्यं गरुडध्वजं वाराहं पुण्डरीकाक्षं नरसिंहं नरकान्तकं व्यक्तं शाश्वतं विष्णु अनन्तं जयव्यव्ययं नारायणं गदाध्यक्ष गोविन्दं कीर्तिभाजनं गोवर्धनोधरं देवं भूधरं भुवनेश्वरं वेत्तारं यज्ञपुरुषं यज्ञेशं यज्ञवाहकं चक्रपाणिं गदापाणिं शङ्खपाणिं नरोत्तमं वैकुण्ठं दुष्टदमनं भूगर्वं पीतवाससं
त्रिविक्रमं त्रिकालज्ञं त्रिमूर्तिं नन्दिकेशरं रामं रामं हयग्रीवं भीमं रौद्रं भवोद्भवं श्रीपीतं श्रीधरं श्रीशं मङ्गलं मङ्गलायुधं दामोदरं दयोपेतं केशवं केशिसूदनं वरेण्यं वरदं विष्णु मानन्दं वसुदेवजं हरिण्यरेतसं दीप्तं पुराणं पुरुषोत्तमं सकलं निष्कलं शुद्धं निर्गुणं गुणशाश्वतं हिरण्यतनुसङ्काशं सूर्याश्रुतसमप्रभं मेघश्यामं चतुर्बाहुं कुशलं कमलेक्षणं ज्योतिरूपमरूपं च स्वरूपं रूपस्थितं सर्वज्ञं सर्वरूपस्थं सर्वेशं सर्वतोमुखं ज्ञानं कूटस्थं चलं ज्ञानदं परमं प्रभुं योगीशं योगनिष्णान्तं योगिनी योगरूपिणम् ईश्वरं सर्वभूतानां वन्दे भूतमयं प्रभुम् इति नामशतं दिव्यं वैष्णवं खलु पापहं व्यासेन कथितं पूर्वं सर्वपापप्रणाशनं यः पठेत् प्रातरुत्थाय स भवेद्वैष्णवो नरः सर्वपापविशुद्धात्मा विष्णुसायुज्यवाप्नुयात् चन्द्रायणसहस्राणि कन्यादानशतानि च कवामलसहस्राणि मुक्तिभागी भवेन्नरः अश्वमेधायुतं पुण्यं फलं प्राप्नोति मानवः। नारद उवाच ॐ वासुदेवं हरिकेशं वामनं जलशायिनं जनार्दनं हरिं कृष्णं श्रीवीक्षं गरुडध्वजं वाराहं पुण्डरीकाक्षं नरसिंहं नरकान्तकं व्यक्तं शाश्वतं विष्णु अनन्तं जयव्यव्ययं नारायणं गदाधक्ष गोविन्दं कीर्तिभाजनं गोवर्धनोधरं देवं भूधरं भुवनेश्वरं वेत्तारं यज्ञपुरुषं यज्ञेशं यज्ञवाहकं चक्रपाणिं गदापाणिं शङ्खपाणिं नरोत्तमं वैकुण्ठं दुष्टदमनं भूगर्वं पीतवाससं त्रिविक्रमं त्रिकालज्ञं त्रिमूर्तिं नन्दिकेशरं रामं रामं हयग्रीवं भीमं रौद्रं भवोद्भवं श्रीपीतं श्रीधरं श्रीशं मङ्गलं मङ्गलायुधं दामोदरं दयोपेतं केशवं केशिसूदनं वरेण्यं वरदं विष्णु मानन्दं वसुदेवजं हरिण्यरेतसं दीप्तं पुराणं पुरुषोत्तमं सकलं निष्कलं शुद्धं निर्गुणं गुणशाश्वतं हिरण्यतनुसङ्काशं सूर्याश्रुतसमप्रभं मेघश्यामं चतुर्बाहुं कुशलं कमलेक्षणं ज्योतिरूपमरूपं च स्वरूपं रूपस्थितं सर्वज्ञं सर्वरूपस्थं सर्वेशं सर्वतोमुखं ज्ञानं कूटस्थं चलं ज्ञानदं परमं प्रभुं योगीशं योगनिष्णान्तं योगिनी योगरूपिणम् ईश्वरं सर्वभूतानां वन्दे भूतमयं प्रभुम् इति नामशतं दिव्यं वैष्णवं खलु पापहं व्यासेन कथितं पूर्वं सर्वपापप्रणाशनं यः पठेत् प्रातरुत्थाय स भवेद्वैष्णवो नरः सर्वपापविशुद्धात्मा विष्णुसायुज्यवाप्नुयात् चन्द्रायणसहस्राणि कन्यादानशतानि च कवामलसहस्राणि मुक्तिभागी भवेन्नरः अश्वमेधायुतं पुण्यं फलं प्राप्नोति मानवः। नारद उवाच ॐ वासुदेवं हरिकेशं वामनं जलशायिनं जनार्दनं हरिं कृष्णं श्रीवीक्षं गरुडध्वजं वाराहं पुण्डरीकाक्षं नरसिंहं नरकान्तकं व्यक्तं शाश्वतं विष्णु अनन्तं जयव्यव्ययं नारायणं गदाधक्ष गोविन्दं कीर्तिभाजनं गोवर्धनोधरं देवं भूधरं भुवनेश्वरं वेत्तारं यज्ञपुरुषं यज्ञेशं यज्ञवाहकं चक्रपाणिं गदापाणिं शङ्खपाणिं नरोत्तमं वैकुण्ठं दुष्टदमनं भूगर्वं पीतवाससं त्रिविक्रमं त्रिकालज्ञं त्रिमूर्तिं नन्दिकेशरं रामं रामं हयग्रीवं भीमं रौद्रं भवोद्भवं श्रीपीतं श्रीधरं श्रीशं मङ्गलं मङ्गलायुधं दामोदरं दयोपेतं केशवं केशिसूदनं वरेण्यं वरदं विष्णु मानन्दं वसुदेवजं हरिण्यरेतसं दीप्तं
पुराणं पुरुषोत्तमं सकलं निष्कलं शुद्धं निर्गुणं गुणशाश्वतं हिरण्यतनुसङ्काशं सूर्याश्रुतसमप्रभं मेघश्यामं चतुर्बाहुं कुशलं कमलेक्षणं ज्योतिरूपमरूपं च स्वरूपं रूपस्थितं सर्वज्ञं सर्वरूपस्थं सर्वेशं सर्वतोमुखं ज्ञानं कूटस्थं चलं ज्ञानदं परमं प्रभुं योगीशं योगनिष्णान्तं योगिनी योगरूपिणम् ईश्वरं सर्वभूतानां वन्दे भूतमयं प्रभुम् इति नामशतं दिव्यं वैष्णवं खलु पापहं व्यासेन कथितं पूर्वं सर्वपापप्रणाशनं यः पठेत् प्रातरुत्थाय स भवेद्वैष्णवो नरः सर्वपापविशुद्धात्मा विष्णुसायुज्यवाप्नुयात् चन्द्रायणसहस्राणि कन्यादानशतानि च कवामलसहस्राणि मुक्तिभागी भवेन्नरः अश्वमेधायुतं पुण्यं फलं प्राप्नोति मानवः। नारद उवाच ॐ वासुदेवं हरिकेशं वामनं जलशायिनं जनार्दनं हरिं कृष्णं श्रीवीक्षं गरुडध्वजं वाराहं पुण्डरीकाक्षं नरसिंहं नरकान्तकं अव्यक्तं शाश्वतं विष्णु अनन्तं जयव्यव्ययं नारायणं गदाधक्ष गोविन्दं कीर्तिभाजनं गोवर्धनोधरं देवं भूधरं भुवनेश्वरं वेत्तारं यज्ञपुरुषं यज्ञेशं यज्ञवाहकं चक्रपाणिं गदापाणिं शङ्खपाणिं नरोत्तमं वैकुण्ठं दुष्टदमनं भूगर्वं पीतवाससं त्रिविक्रमं त्रिकालज्ञं त्रिमूर्तिं नन्दिकेशरं रामं हयग्रीवं भीमं रौद्रं भवोद्भवं श्रीपीतं श्रीधरं श्रीशं मङ्गलं मङ्गलायुधं दामोदरं दयोपेतं केशवं केशिसूदनं वरेण्यं वरदं विष्णु मानन्दं वसुदेवजं हरिण्यरेतसं दीप्तं पुराणं पुरुषोत्तमं सकलं निष्कलं शुद्धं निर्गुणं गुणशाश्वतं हिरण्यतनुसङ्काशं सूर्याश्रुतसमप्रभं मेघश्यामं चतुर्बाहुं कुशलं कमलेक्षणं ज्योतिरूपमरूपं च स्वरूपं रूपस्थितं सर्वज्ञं सर्वरूपस्थं सर्वेशं सर्वतोमुखं ज्ञानं कूटस्थं चलं ज्ञानदं परमं प्रभुं योगीशं योगनिष्णान्तं योगिनी योगरूपिणम् ईश्वरं सर्वभूतानां वन्दे भूतमयं प्रभुम् इति नामशतं दिव्यं वैष्णवं खलु पापहं व्यासेन कथितं पूर्वं सर्वपापप्रणाशनं यः पठेत् प्रातरुत्थाय स भवेद्वैष्णवो नरः सर्वपापविशुद्धात्मा विष्णुसायुज्यवाप्नुयात् चन्द्रायणसहस्राणि कन्यादानशतानि च कवामलसहस्राणि मुक्तिभागी भवेन्नरः अश्वमेधायुतं पुण्यं फलं प्राप्नोति मानवः। नारद उवाच ॐ वासुदेवं हरिकेशं वामनं जलशायिनं जनार्दनं हरिं कृष्णं श्रीवीक्षं गरुडध्वजं वाराहं पुण्डरीकाक्षं नरसिंहं नरकान्तकं अव्यक्तं शाश्वतं विष्णु अनन्तं जयव्यव्ययं नारायणं गदाधक्ष गोविन्दं कीर्तिभाजनं गोवर्धनोधरं देवं भूधरं भुवनेश्वरं वेत्तारं यज्ञपुरुषं यज्ञेशं यज्ञवाहकं चक्रपाणिं गदापाणिं शङ्खपाणिं नरोत्तमं वैकुण्ठं दुष्टदमनं भूगर्वं पीतवाससं त्रिविक्रमं त्रिकालज्ञं त्रिमूर्तिं नन्दिकेशरं रामं हयग्रीवं भीमं रौद्रं भवोद्भवं श्रीपीतं श्रीधरं श्रीशं मङ्गलं मङ्गलायुधं दामोदरं दयोपेतं केशवं केशिसूदनं वरेण्यं वरदं विष्णु मानन्दं वसुदेवजं हरिण्यरेतसं दीप्तं पुराणं पुरुषोत्तमं सकलं निष्कलं शुद्धं निर्गुणं गुणशाश्वतं हिरण्यतनुसङ्काशं सूर्याश्रुतसमप्रभं मेघश्यामं चतुर्बाहुं कुशलं कमलेक्षणं ज्योतिरूपमरूपं च स्वरूपं रूपस्थितं सर्वज्ञं सर्वरूपस्थं सर्वेशं सर्वतोमुखं
ज्ञानं कूटस्थं चलं ज्ञानदं परमं प्रभुं योगीशं योगनिष्णान्तं योगिनी योगरूपिणम् ईश्वरं सर्वभूतानां वन्दे भूतमयं प्रभुम् इति नामशतं दिव्यं वैष्णवं खलु पापहं व्यासेन कथितं पूर्वं सर्वपापप्रणाशनं यः पठेत् प्रातरुत्थाय स भवेद्वैष्णवो नरः सर्वपापविशुद्धात्मा विष्णुसायुज्यवाप्नुयात् चन्द्रायणसहस्राणि कन्यादानशतानि च कवामलसहस्राणि मुक्तिभागी भवेन्नरः अश्वमेघायुतं पुण्यं फलं प्राप्नोति मानवः। नारद उवाच ॐ वासुदेवं हरिकेशं वामनं जलशायिनं जनार्दनं हरिं कृष्णं श्रीवीक्ष्यं गरुडध्वजं वाराहं पुण्डरीकाक्षं नरसिंहं नरकान्तकं व्यक्तं शाश्वतं विष्णु अनन्तं जयव्यव्ययं नारायणं गदाधक्ष गोविन्दं कीर्तिभाजनं गोवर्धनोधरं देवं भूधरं भुवनेश्वरं वेत्तारं यज्ञपुरुषं यज्ञेशं यज्ञवाहकं चक्रपाणिं गदापाणिं शङ्खपाणिं नरोत्तमं वैकुण्ठं दुष्टदमनं भूगर्वं पीतवाससं त्रिविक्रमं त्रिकालज्ञं त्रिमूर्तिं नन्दिकेशरं रामं रामं हयग्रीवं भीमं रौद्रं भवोद्भवं श्रीपीतं श्रीधरं श्रीशं मङ्गलं मङ्गलायुधं दामोदरं दयोपेतं केशवं केशिसूदनं वरेण्यं वरदं विष्णु मानन्दं वसुदेवजं हरिण्यरेतसं दीप्तं पुराणं पुरुषोत्तमं सकलं निष्कलं शुद्धं निर्गुणं गुणशाश्वतं हिरण्यतनुसङ्काशं सूर्याश्रुतसमप्रभं मेघश्यामं चतुर्बाहुं कुशलं कमलेक्षणं ज्योतिरूपमरूपं च स्वरूपं रूपस्थितं सर्वज्ञं सर्वरूपस्थं सर्वेशं सर्वतोमुखं ज्ञानं कूटस्थं चलं ज्ञानदं परमं प्रभुं योगीशं योगनिष्णान्तं योगिनी योगरूपिणम् ईश्वरं सर्वभूतानां वन्दे भूतमयं प्रभुम् इति नामशतं दिव्यं वैष्णवं खलु पापहं व्यासेन कथितं पूर्वं सर्वपापप्रणाशनं यः पठेत् प्रातरुत्थाय स भवेद्वैष्णवो नरः सर्वपापविशुद्धात्मा विष्णुसायुज्यवाप्नुयात् चन्द्रायणसहस्राणि कन्यादानशतानि च कवामलसहस्राणि मुक्तिभागी भवेन्नरः अश्वमेघायुतं पुण्यं फलं प्राप्नोति मानवः। नारद उवाच ॐ वासुदेवं हरिकेशं वामनं जलशायिनं जनार्दनं हरिं कृष्णं श्रीवीक्ष्यं गरुडध्वजं वाराहं पुण्डरीकाक्षं नरसिंहं नरकान्तकं व्यक्तं शाश्वतं विष्णु अनन्तं जयव्यव्ययं नारायणं गदाधक्ष गोविन्दं कीर्तिभाजनं गोवर्धनोधरं देवं भूधरं भुवनेश्वरं वेत्तारं यज्ञपुरुषं यज्ञेशं यज्ञवाहकं चक्रपाणिं गदापाणिं शङ्खपाणिं नरोत्तमं वैकुण्ठं दुष्टदमनं भूगर्वं पीतवाससं त्रिविक्रमं त्रिकालज्ञं त्रिमूर्तिं नन्दिकेशरं रामं रामं हयग्रीवं भीमं रौद्रं भवोद्भवं श्रीपीतं श्रीधरं श्रीशं मङ्गलं मङ्गलायुधं दामोदरं दयोपेतं केशवं केशिसूदनं वरेण्यं वरदं विष्णु मानन्दं वसुदेवजं हरिण्यरेतसं दीप्तं पुराणं पुरुषोत्तमं सकलं निष्कलं शुद्धं निर्गुणं गुणशाश्वतं हिरण्यतनुसङ्काशं सूर्याश्रुतसमप्रभं मेघश्यामं चतुर्बाहुं कुशलं कमलेक्षणं ज्योतिरूपमरूपं च स्वरूपं रूपस्थितं सर्वज्ञं सर्वरूपस्थं सर्वेशं सर्वतोमुखं ज्ञानं कूटस्थं चलं ज्ञानदं परमं प्रभुं योगीशं योगनिष्णान्तं योगिनी योगरूपिणम् ईश्वरं सर्वभूतानां वन्दे भूतमयं प्रभुम् इति नामशतं दिव्यं वैष्णवं खलु पापहं व्यासेन कथितं पूर्वं सर्वपापप्रणाशनं यः पठेत् प्रातरुत्थाय
सो भवेद्वैश्वणो नरः सर्वपापविशुद्धात्मा विष्णुसायुज्यवाप्नुयात् चन्द्रायणसहस्राणि कन्यादानशतानि च कवामलसहस्राणि मुक्तिभागी भवेन्नरः अश्वमेघायुतं पुण्यं फलं प्राप्नोति मानवः। इति श्रीविष्णुसहस्रनामस्तोत्रं नारायणार्पणमस्तु। ॐ नारायणाय नमः।